नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं चम्पूरामायणस्य प्रश्नोत्तरस्य प्रथमभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। चम्पूरामायणं कीदृशं काव्यं भवति? चम्पूकाव्यं। चम्पूरामायणस्य कर्ता कः? भोजराजः अथवा भोजदेवः। कस्मात् कारणात् चम्पूरामायणं चम्पूकाव्यं भवति? गद्यपद्ययोः मिश्रणत्वात् अतः उच्यते गद्यपद्यमयं मिश्रं चम्पूरित्यभिधीयते। चम्पूरामायणस्य उपजीव्य काव्यं किं भवति? रामायणं। रामायणस्य कथावस्तु आनीय भोजराजः यदेव चम्पूकाव्यम् अरचयत् तस्य चम्पूग्रन्थस्य नाम किम्? चम्पूरामायणम्। चम्पूरामायणे कस्य कथा वर्णिता अस्ति? यथा रामायणे रामस्य कथा वर्णिता अस्ति तथैव चम्पूरामायणे रामस्य कथा सुन्दरत्वेन वर्णिता अस्ति। देवर्षि नारदाः मूलरामायणस्य कथां कम एव श्रावितवान्? वाल्मीकिं। नारद सकाशात् कथां श्रुत्वा वाल्मीकि मुनिः कस्याः नदीतीरम् अगच्छत्? तमसा नदीतीरम्। वाल्मीकिना साकं कः शिष्याः तमसा नदीकूलम् अगच्छत्? याज्ञवल्क्यः। यदा वाल्मीकि स्नानम् अकरोत् तदा वृक्षोपरि कौद्रौ संभोगम् अकुरुताम्। क्रोञ्ची क्रोञ्चौ व्याधः कस्मिन् शराघातम् अकरोत्? क्रोञ्चे। क्रोञ्च वियोगात् का विरह क्लेशम् अनुभूतवती? क्रोञ्ची। क्रोञ्च शोकम् दृष्ट्वा कस्य मुखारविन्दात् श्लोकाः आगताः? वाल्मीकेः। यथा मानिषाद प्रतिष्ठां त्वमगमः शाश्वतीः समा यत्क्रोञ्च मिथुनादेकमवधीः काममोहितम्। तमसा नदीकूले व्याधम् अभिसप्य कः स्वमाध्यन्दिन कार्यम् समापितवान्? वाल्मीकिः। सर्वेषां जीवानां पितामहः कः? ब्रह्मा। वाल्मीकि कस्य पूजार्चनादिकम् अकरोत्? ब्रह्मणः। कस्य आदेशेन वाल्मीकि रामायणम् अरचयत्? ब्रह्मणः। श्रीरामचरित्रम् रचयितुं वाल्मीकिं कः उपदेशम् अददात्? ब्रह्मा। सृष्टिकर्ता कः? ब्रह्मा। रामायण काव्यं कः निर्माणम् अकरोत्? वाल्मीकि। रामायण काव्य रचनायाः परं चिन्तायां निमग्नः कः आसीत्? वाल्मीकि। वाल्मीकि कस्यां चिन्तायां निमग्नः आसीत्? रामायण काव्यधारक चिन्तायां। यदा वाल्मीकि चिन्तायां मग्नः आसीत् तदा कौद्रौ आगतवन्तौ लवकुशौ। कुशलवयोः कृते कः रामायण काव्यं पाठितवान्? वाल्मीकि। कौद्रौ अध्ययनात् परं रामायण काव्यस्य गानम् अकुरुतां लवकुशौ। लवकुशयोः रामायण गाने कः सन्तुष्टो अभवत्? श्रीरामः। अयोध्यानगर्याः स्थापनां कः अकरोत्? राजा दशरथः। राजा दशरथः कस्याः नगर्याः प्रतिष्ठाम् अकरोत्? अयोध्यानगर्याः। सर्वादौ दशरथः कीदृशः आसीत्? सन्तानहीनः आसीत्। दशरथस्य मन्त्रिणः नाम किम्? सुमन्तः। विभाण्डकः कः? ऋष्यशृङ्गस्य पिता। ऋष्यशृङ्गस्य पितुः नाम किम्? विभाण्डकः। सन्तान प्राप्ति विषये सुमन्ताः दशरथं
कम विषयं स्मारितवान् विभाण्डक पुत्रस्य ऋष्यशृङ्गस्य अनुकंपया भवान् दशरथः संतानवान् भविष्यति इति आचार्यः सनत्कुमारः सूचनाम् अददात्। दशरथः संतानवान् भविष्यति इति सूचनाम् कः ऋषिः अददात्? आचार्य सनत्कुमार ऋषिः। दशरथस्य पुत्री का शान्ता, श्रीरामस्य भगिनी का शान्ता, शान्तया सह दशरथः कस्य विवाहं कारितवान्? ऋष्यशृङ्गस्य। दशरथः कीदृशं यागम् अकरोत्? अश्वमेधयागम्। कस्याः नदीकूले दशरथः अश्वमेधयागम् अकरोत्? सरयू नदीकूले। कस्मात् कारणात् दशरथः सरयू नदीकूले अश्वमेधयागम् अकरोत्? पुत्र प्राप्ति कारणात्। यदा सरयू नदीकूले दशरथः अश्वमेधयागम् अकरोत् तदा देवान् कः पीडितवान्? लंकापति रावणः। लंकापतिः कः? रावणः। रावणात् मुक्तिं प्राप्तुं सर्वे देवाः कस्य स्तुतिम् अकुर्वन्? भगवान् नारायणस्य। नारायणः कस्मात् समुद्रात् निरगमत्? क्षीरसमुद्रात्। क्षीरसमुद्रात् कः दिव्यदेहं धृत्वा समागच्छत्? भगवान् नारायणः। देवानां पुरस्तात् कः दिव्यदेहं धृत्वा उपस्थितः अभवत्? भगवान् नारायणः। नारायणः केभ्यः अभयवरम् अददात्? पीडितदेवेभ्यः। अभयवरं प्रदाय कः देवेभ्यः अंतर्धानम् अभवत्? भगवान् नारायणः। ब्रह्मणः जृम्भारम्भे कः ब्रह्मणः निकटम् आगच्छत्? जाम्बवान्। अद्य एतावत् पर्यन्तं प्रथमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः द्वितीयभागस्य विषये वयम् आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।